నమో నారాయణ. జై శ్రీకృష్ణ, జై గోవింద. శ్రీమన్నారాయణంలోని 91వ దశకం భక్తి స్వరూప వర్ణనము. శ్రీకృష్ణ త్వత్పదోపాసనమభయతమం బద్ధమిథ్యార్థదృష్టేః మర్త్యస్యార్థస్య మన్యే వ్యపసరతి భయం येन सर्वात्मनैव यत्तावत्त्वत्प्रणीतानिह भजनविधि नास्थितो मोहमार्गे धावन्नप्यावृताक्षः स्खलति न कुहाचिदेव देवाखिलात्मन् भूमन् कायेन वाचा मुहुरपि मनसा त्वत्बलप्रेरितात्मा यद्यत् कुर्वे समस्तं तदिह परतरे त्वय्यसावर्पयामि जात्यापीह स्वपाकः त्वयि निहितमनः कर्मवागीन्द्रयार्धप्राणो विश्वं पुनीते न तु विमुखमनास्त्वत्पदाद्विप्रवर्यः भीतिर्नामद्वितीयाद्भवति ननु मनः कल्पितं च द्वितीयं तेनैक्याभ्यासशीलो हृदयमिह यथाशक्तिबुद्ध्या निरुन्ध्यां माया विद्धेतु तस्मिन् पुनरपि न तथा भाति मायाधिनाथं तं त्वां भक्त्या महत्या सततमनुभजन्नीश भीतिं विजह्याम् भक्तेरुत्पत्तिवृद्धि तव चरणजुषां सङ्गमेनैव पुंसाम् आसाद्यै पुण्यभाजाम् श्रिय इव जगति श्रीमतां सङ्गमेन तत्सङ्गो देवभूयान्मम खलु सततं तन्मुखादुन्मिषद्भिः त्वन्माहात्म्यप्रकारैः भवति च सुदृढा भक्तिरुद्धूतपापा श्रेयो मार्गेषु भक्तावधिकबहुमतिः जन्मकर्माणि भूयो गायन् क्षेमाणि नामान्यपि तदुभयतः प्रधृतं प्रधृतात्मा उद्यद्धासः कदाचित् कुहचिदपि रुदन् पापि गर्जन् प्रगायन् उन्मादीव प्रनृत्यन्नयि कुरु करुणां लोकबाह्याश्चर्येयम् भूतान्येतानि भूतात्मकमपि सकलं पक्षिमात्स्यान् मृगादीन् मर्त्यान् मित्राणि शत्रूनपि यमितमतिः त्वन्मयान्यानमानि त्वत्सेवायां हि सिद्ध्यैन्मम तव कृपया भक्तिदार्ढ्यं विरागः त्वत्तत्त्वस्यावबोधोऽपि च भुवनपते यत्नभेदं विनैव नो मुह्यन् क्षुद्रुडाद्यैर्भवसरणिभवैः त्वन्निलीनाशयत्वात् चिन्ता सातत्यशाली मिशलवमपि त्वत्पदादप्रकम्पः इष्टानिष्टेषु तुष्टिव्यसनविरहितो मायिकत्वावबोधात् ज्योत्स्नाभिस्त्वन्नखेन्धोः अधिकशिशिरितेनात्मना सञ्चरेयम् भूतेष्वेषु त्वदैकस्मृतिसमधिगतौ नाधिकारोऽधुना चेत् त्वत्प्रेमत्व्यत्कमैत्री जडमतिषु कृपा द्वित्सु भूयादुपेक्षा अर्चायां वा समर्चा कुतुकम् उरुतरश्रद्धया वर्धतां मे त्वत्संसेवी तथापि द्रुतमुपलभते भक्तलोकोत्तमत्वम् आवृत्या त्वत्स्वरूपं क्षितिबलमरुदाद्यात्मना विक्षिपन्ति जीवान् भूयिष्ठकर्मावलिविवशगतीन् दुःखजाले क्षिपन्ति तन्मायामाभिभूमन्मामयि भुवनपते कल्पते तत्प्रशान्त्यै तत्पादे भक्तिरेवेत्यवददै विभो सिद्धयोगी प्रबुद्धः दुःखान्यालोक्य जन्तुष्वलमुदितविवेकोऽहम् आचार्यवर्यात् लब्ध्वा त्वद्रूपतत्त्वं गुणचरितकथात्युद्भवद्भक्तिभूमा मायामेनां तरित्वा परमसुखमये त्वत्पदे मोदिता हे तास्यायं पूर्वरङ्गः पवनपुरपते नाशयाशेषरोगान्
హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. జై శ్రీకృష్ణ జయ గోవింద. శ్రీమన్నారాయణంలోని భక్తి స్వరూప వర్ణనము అను 91వ దశకం సమాప్తం.